अर्धवार्षिक परीक्षा प्रश्नपत्र 2015-16 श्रेणी षष्ठ विषय संस्कृत पूर्ण संख्या 50। प्रश्न नंबर 1 संस्कृत भाषया उत्तरं लिखत। कः राष्ट्रस्य आधारः? उत्तर परिवारः राष्ट्रस्य आधारः। ख किं साधुक्तम्? उत्तर वनं रक्षति रक्षितः अतः इति साधुक्तम्। ग रामेश्वरं केन प्रतिष्ठितम्? उत्तर भगवता रामेण रामेश्वरं प्रतिष्ठितम्। घ किं नाम द्विवचनम्? उत्तर यत्र संख्याद्वयस्य ज्ञानं भवति तत् द्विवचनम्। तीर्थदर्शनं जननं मनसि किं जनयति? उत्तर तीर्थदर्शनं जननं मनसि दिव्यभावनां जनयति च। किम् अस्माकं जीवनम् अस्ति? उत्तर वनम् अस्माकं जीवनम् अस्ति। प्रश्न नंबर 2 तीर्थभूमिः अथवा वनं विषये संस्कृतेन पञ्चवाक्यानि लिखत। उत्तर क तीर्थभूमिः। भारतभूमिः तीर्थभूमिः इति परिचितः। अत्र अनेकानि तीर्थस्थानानि विराजन्ते। तीर्थदर्शनं जननं मनसि दिव्यभावनां जनयति। गङ्गादिनदीनां तटदेशे भारतस्य प्रमुखानि तीर्थस्थानानि सन्ति। एतेषु तीर्थस्थानेषु नीलाचलम् अन्यतमम्। ख वनम्। वनम् अस्माकं जीवनम् अस्ति। अत्र अनेके वृक्षाः अनेके पक्षिणः सन्ति। वने ऋषयः निवसन्ति। वनम् अङ्गारम्लं गृहीत्वा अम्लजानं त्यजति। तेन वयं जीवामः। प्रश्न नंबर 3 मातृभाषया अनुवादं कुरुत। वने एकः तडागः अस्ति। उत्तर वनरे गोटिए पोखरी अछि। ख भारते भगवतः शङ्करस्य 12 ज्योतिर्लिङ्गानि सन्ति। उत्तर भारतरे भगवान शङ्करଙ୍କର 12 ज्योतिर्लिङ्ग अछि। ग सर्वान् नीत्वा परिवारः भवति। उत्तर ସମସ୍ତଙ୍କୁ ନେଇ ପରିବାର ହୁଏ। ଘ ଯତ୍ର ସଂଖ୍ୟାଦ୍ୱୟାत् ଅଧିକ ଜ୍ଞାनं ଭवति ତଦ୍ ବହୁବଚନम्। उत्तर ଯେଉଁଠାରେ ସଂଖ୍ୟା ଦ୍ୱୟରୁ ଅଧିକ ଜ୍ଞାନ ହୁଏ ତାହା ବହୁବଚନ। ପୁରୀ ନଗରେ ଶ୍ରୀ ଜଗନ୍ନାଥस्य ବିଶାଳଂ ମନ୍ଦିରମ୍ अस्ति। उत्तर ପୁରୀ ନଗରରେ ଶ୍ରୀ ଜଗନ୍ନାଥଙ୍କର ବିରାଟ ମନ୍ଦିର ଅଛି। च वनम् अस्माकं जीवनम् अस्ति। उत्तर ବଣ ଆମମାନଙ୍କର ଜୀବନ ଅଟେ। ପ୍ରଶ୍ନ ନମ୍ବର 4 ସଂସ୍କୃତେନ ଅନୁବାଦଂ କୁରୁତ। ପୋଖରୀ ଚାରିପାଖରେ ବିଭିନ୍ନ ପ୍ରକାର ଗଛ ଅଛି। କ ଉତ୍ତର ପୁଷ୍କରିଣାଂ परितः विविधाः वृक्षाः सन्ति।
ଖ ସମସ୍ତଙ୍କର ମନର ଅବସ୍ଥା ମା ହିଁ ଜାଣେ। ଉତ୍ତର ସର୍ବେଷାଂ ମନସଃ ଅବସ୍ଥାଂ ମାତା ହିଁ ଜାନାତି। ଗ ଉତ୍ତର ଭାରତରେ ବହୁତ ତୀର୍ଥସ୍ଥାନ ଅଛି। उत्तर भारते बहूनि तीर्थस्थानानि सन्ति। घ रामंकर मु दास अटे। उत्तर अहम रामस्य दासः अस्मि। व मु सेठारे पढुछि। उत्तर अहम तत्र पठामि। च आम्भेमाने जाउछु। उत्तर वयम गच्छामः। प्रश्न नंबर 5 शून्य स्थानानि पूरयत। क वयम वनम डेस। उत्तर वयम वनम रक्षामः। ख रामं डेस भजे। उत्तर रामं रमेशं भजे। ग वने डेस सन्ति। उत्तर वने औषधयः सन्ति। प्रश्न नंबर 6 पादपुराणं कुरुत। क करणं मधुरं डेस मधुरम्। उत्तर करणं मधुरं चरणं मधुरम्। ख गीतं मधुरं डेस मधुरम्। उत्तर गीतं मधुरं पीतं मधुरम्। ग रामाय डेस नमः। उत्तर रामाय तस्मै नमः। घ डेस मामुद्धर। उत्तर हे राम मामुद्धर। व वचनं मधुरं डेस मधुरम्। उत्तर वचनं मधुरं चरितं मधुरम्। च रामात् नास्ति परायणं डेस। उत्तर रामात् नास्ति परायणं परतरम्। प्रश्न नंबर 7 संस्कृतेन वाक्यानि रचय। उत्तर पश्यन्ति बालकाः कृष्णफलकं प्रति पश्यन्ति। 2 पुरतः मातुः पुरतः पुत्रः क्रीडति। 3 करोति। उत्तर सः सत्कार्यं करोति। 4 विकासः। उत्तर पुष्पाणां विकासः भवति। 5 पतन्ति। उत्तर वृक्षात् पत्राणि पतन्ति। 6 बहूनि। उत्तर बहूनि मन्दिराणि अत्र सन्ति। प्रश्न नंबर 8 रेखांकित पदानां भ्रमं संशोधयत। क रामं तस्मै नमः। उत्तर रामाय तस्मै नमः। ख 12 शक्तिपीठानि आराधनायाः प्रमुखकेन्द्राणि सन्ति। उत्तर 52 शक्तिपीठानि आराधनायाः प्रमुखकेन्द्राणि सन्ति। ग वनम् अहं रक्षामः। उत्तर वनं वयं रक्षामः। घ तत्र सर्वे लघुजनान् मानयन्ति। उत्तर तत्र सर्वे गुरुजनान् मानयन्ति। व पिता लिखसे।
उत्तर त्वं लिखसि। प्रश्न नंबर 9 संधि विच्छेदं कुरुत। परिवारस्तु परिवारः जुक्तत्तु परिवारस्तु पाणिर्मधुरः। उत्तर पाणिः जुक्त मधुरः पाणिर्मधुरः। प्रश्न मामुद्धर। उत्तर मां जुक्त उद्धर मामुद्धर। प्रश्न सुदर्शनश्च। उत्तर सुदर्शनः जुक्त च सुदर्शनश्च। धन्यवाद।